ॐ श्री तुलसी स्तोत्रम् जगद्धात्री नमस्तुभ्यं विष्णोश्च प्रियवल्लभे यतो ब्रह्मादयो देवाः सृष्टिस्थित्यन्तकारिणः नमस्तुलसी कल्याणी नमो विष्णुप्रिये शुभे नमो मोक्षप्रदे देवी नमः सम्पत्प्रदायिके तुलसी पातु मां नित्यं सर्वापद्योऽपि सर्वदा कीर्तितावापि स्मृत्यापि पवित्रयति मानवम् नमामि शिरसा देवीं तुलसीं विलसत्तमम् या दृष्ट्वा पापिनो मर्त्योः मुच्यन्ते सर्वकिल्बिषात् तुलस्या रक्षितं सर्वं जगदेच्छराचरम् यानि सर्वाणि पापानि दृष्ट्वा पापिभिर्नरैः नमस्तलस्यतीतराम् यस्यै बद्धाञ्जलिकलेवरे कलयति सुखं सर्वं स्त्रियो वैश्यास्तता परे तुलस्यानं वरं किञ्चित् देवतं जगतीतले मया पवित्रतो लोके विष्णुसङ्गेन वैष्णवः तुलस्या पल्लवं विष्णो शिरस्यारोपितं कलौ आरोपयति सर्वाणि श्रेयांसि वरमस्तके तुलस्यां सकला देवा वसन्ति सततं यतः आतस्तोमरकीयल्लोके सर्वानेवान्यरक्षयन् नमस्तुलसी सर्वज्ञे पुरुषोत्तमवल्लभे पाहि मां सर्वपापेभ्यः सर्वसम्पत्प्रदायिके फलश्रुतिः इति स्तोत्रं पुरा गीतं पुण्डरीकेण धीमता विष्णुमर्चयतां नित्यं शोभनैस्तुलसीदलैः तुलसी श्रीमहालक्ष्मी विद्यालक्ष्मी यशस्विनी धर्माधर्मासना देवी देवदेवमनप्रिया लक्ष्मी प्रियसखी देवीर्ऊर्भूरमिरचला चला षोडशैतानि नामानि तुलस्या कीर्तये नरः लभते सुतरां भक्तिम् अन्ते विष्णुं पदं लभेत् तुलसी भूर्महालक्ष्मीः पद्मिनी श्रीहरिप्रिया तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायणमनःप्रिये इति श्री तुलसीस्तोत्रम् सम्